పర్వతాలను ఇంకా పువ్వులను ధ్యానలింగానికి అర్పించారు. పంచభూత క్రియ invoking a certain aspect of Shiva known పంచభూత క్రియ శివుడిలోని భూతేశ్వరుడు అనే అంశాన్ని ఆవాహన చేస్తుంది. समर्पयामि श्री गुरुचरण कमलेभ्यो नमः. आचमनीयं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः. पुष्पांजलि. गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः. अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः. श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि. अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः. पुष्पाञ्जलिं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः. संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्य साम्राज्य पूजनाभ्यां नमो नमः. श्री गुरुपादुकाभ्यां कवित्ववाराशिः सागराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्यां दूरीकृतानं रविपद्धतेभ्यां नमो नमः. श्री गुरुपादुकाभ्यां
सर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायुधाभ्यां गुरुभक्तिकाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिषादराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानं प्रविपर्ततेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीपतितां समेयो कदाचिदव्याशु धरेन्द्रवर्या मूकाश्रवाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदाहृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टगतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्धपरम्पराभ्यां तापत्रयाधीन्द्रखगेश्वराभ्यां जाड्यादिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां एतदेशप्रसूतस्य